राधेकृष्ण ओम श्री गुरुभ्यो नमः। नारायणीयम दशकं नंबर 41 पूतने मोक्षः ट्यून मोक्षः। ब्रजेश्वर शौरि बचो निशम्य समाव्रजन् ध्वनिभीतचेताः निष्पिष्ट निःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वाम् निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्ताः त्वत्पादितं घोरपिशाचदेहं देहोर्विदूरेत कुटारकृतं त्वत्पीतपूतस्तनतच्चरीर समुच्चलन्मुच्चतरो हि धूमः शङ्कामदादागरवः किमेषः किं चान्तनोकौ स्फुलबोधवेदी मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामभिस्यात् इत्युल्लपन् वल्लवतल्लजेभ्यः त्वं पूतनामादनुता सुगन्धिम् चित्रं पिशाच्यान् हतः कुमारः चित्रं पुरैवा कति सौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाङ्क्षीत् दिने दिने तत्प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादैव वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासम् इतः कदा सङ्कुलितागमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागतः प्रत्यगमभ्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्यपानं त्वयीश किं न कृतं वधूभिः भवद्बपुस्पर्शन कौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं बतुलामलासीः निपाययन्ती स्तनमङ्गकं त्वां विलोकयन्ती वदनं विहसन्ती दशां यशोदा कथमां न बेजे सादादृशः पाहि हरे गदान्मां। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। राधे कृष्ण।